ధ్యానం వందే శంభుర వందే జగత్కారణం వందే పన్నగభూషణం మృగధరం వందే పశూనా పతి వందే సూర్య శాంకవహ్నినయనం వందే ముకుంద ప్రియం వందే భక్తజనాశ్రయం వరద వందే శివం శంకరం ఇప్పుడు అభిషేక శ్లోకాలు చెప్తా नमस्ते रुद्रमन्यव उतोत इषवे नमः नमस्ते अस्तु धन्वने ते नमो नमः याते रुद्रशिवा तनुशान्ता तस्यैर्नमो नमः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय ते नमः सहस्रबाहवेतुभ्यं नमो मीढुष्टमाय ते कपर्दिने का नमस्तुभ्यं कालरूपाय ते नमः नमस्ते चात्तशस्त्राय नमस्ते शूलपाणये हिरण्यपाणये तुभ्यं हिरण्यपतये नमः नमस्ते वृक्षरूपाय हरिकेशाय ते नमः पशूनां पतये तुभ्यं पथीनां पतये नमः पुष्टानां पतये तुभ्यं क्षेत्राणां पतये नमः आततायिस्वरूपाय वनानां पतये नमः रोहिताय स्थपतये वृक्षाणां पतये नमः नमस्ते मन्त्रिणे साक्षात् कक्षाणां पतये नमः ओषधीनां च पतये नमः साक्षात् साक्षात्परात्मने उच्चेर्घोषाय देवाया पत्तीनां पतये नमः सत्त्वानां पतये तुभ्यं वनानां पतये नमः सहमानाय शान्ताय शङ्कराय नमो नमः आदीनां पतयेतुभ्यं व्याधीनां पतये नमः ककुभाय नमस्तुभ्यं नमस्तेऽस्तु निशङ्गिणे स्तेनानां पतयेतुभ्यं कृत्रिमाय नमो नमः तस्कराणां नमस्तुभ्यं पतये पापहारिणे वञ्चते परिवञ्चते स्थायूनां पतये नमः नमो निचेरवेतुभ्यम् अरण्यपतये नमः उष्णीषिणे नमस्तुभ्यं नमस्ते परमात्मने विस्मृताय नमस्तुभ्यम् आसीनाय नमो नमः शयनाय नमस्तुभ्यं सुषुप्ताय नमो नमः प्रबुद्धाय नमस्तुभ्यं स्थिताय परमात्मने सभारूपाय ते नित्यं सभायाः पतये नमः नमः शिवाय साम्बाय ब्रह्मणे सर्वसाक्षिणे